ओम श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। श्री भगवानुवाच, इदं शरीरं कौन्तेय क्षेत्रमित्य विधीयते, एतद् यो वेत्ति तं प्राहु क्षेत्रज्ञ इति तद्विदः, क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत, क्षेत्रक्षेत्रज्ञयोर्ज्ञानं यत्यज्ञानं मतं मम, तच्छेत्रं यच्य यादृक्च यद्विकारी यतश्च यत्, स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक्, ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च, इन्द्रियाणि दशैकं च पञ्चचैन्द्रियगोचरः, इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतनाधृतिः। एतच्छेत्रं समासेन सवीकारामुदारितम्, अमानित्वा मदम्भित्वा महिंसा छान्तिरार्जवम्, आचार्योपासनं शौचं स्थैर्यमात्मा विनिग्रहः। इन्द्रियार्थेषु वैराग्य मनहंकार एव च, जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्, असक्तिरनभिस्वङ्गः पुत्रद्वारा गृहादिषु, नित्यं च समचित्तत्व निष्ठानिष्टोपपत्तिषु। मयि चानन्य योगेन भक्तिरव्यभिचारिणि, बिभिक्त देश सेवित्वा मरतिर्जन संसदि। अध्यात्म ज्ञान नित्वत्वं तत्त्वज्ञानार्थदर्शनम्, एतज्ज्ञानमिति प्रोक्त मज्ञानं यदतोऽन्यथा, ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ज्ञात्वामृतमश्नुते। अनादिमत्परं ब्रह्म न सत्तन्ना सदुच्यते, सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं, सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम्, असक्तं सर्वभृत्यैव निर्गुणं गुणभोक्तृच, बहिरन्तश्च भूताना मचरं चरमेव च, सूक्ष्मत्वात्तदविज्ञेयं दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तमिव चास्थितं, भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च, ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते। ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्, इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः। मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते, प्रकृतिं पुरुषं चैव विद्यानादि उभावपि, विकारांश्च गुणांश्चैव विद्धि प्रकृतिसंभवान्। कार्यकरणकर्तृत्वे हेतुः प्रकृतिरुच्यते, पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान्गुणान्, कारणं गुणसङ्गस्य सदसद्यो निजन्मसु। उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः, परमाप्नेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः। य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह, सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते। ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना, अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे, अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते। तेऽपि चातिरन्तेभ्य मृत्युं श्रुतिपरायणः, यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं, क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं, विनश्यत्स्वविनश्यन्तं यः पश्यति स पश्यति। समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं, न हि नस्त्यात्मनात्मानं ततो याति परां गतिं। प्रकृतेव च कर्माणि क्रियमाणानि सर्वशः, यः पश्यति तथात्मानमकर्तारं स पश्यति। यदा भूतपृथग्भावमेकस्थमनुपश्यति, तत एव च विस्तारं ब्रह्म सम्पद्यते तदा।
अनादित्वा निर्गुणत्वात् परमात्मा यमव्ययः शरीरस्थोपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सूक्ष्माद् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाश यत्येकः कृत्स्नं लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्र क्षेत्रज्ञयोरेव मनन्तरं ज्ञानचक्षुषा भूत प्रकृति मोक्षं च ये विदुर्यान्ति ते परम् ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्यायः।